श्रीगणेशाय नमः नारदुवाच शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमवक्रतुण्डच्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकम् लम्बोदरं पञ्चमं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रच्च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं या पठेन्नरः न च तस्य भय तस्विद्धीक प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन गणपति स्तोत्रम् षड्भिर्मासे फलम् लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्य च लिखित्वा य समर्पयेत् तस्य विद्या भवे सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं गणपतिस्तोत्रं सम्पूर्णम्